स्वस्ति नो बृहस्पतिर्ददातु। ओम शांति शांति शांतिः। ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं दत्तासि। त्वमेव केवलं भर्तासि। त्वमेव सर्वं कलिद्धं ब्रह्मासि। त्वं साक्षादात्मास्मीत्यं ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानव शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्धत्तात् अवधातारातात् सर्वतो मां पाहि पाहि। नमस्तुभ्यं नमस्तुभ्यं हासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। गणादिं पूर्वमुच्चार्य वर्णादींस्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसीतं तारेण रुद्धम् एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्नादम् सङ्गहितः सन्धिः। दियो स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् अयत्री सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा संयोवाचत्वा विघ्नात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। ओम दं दुर्गायै नमः। ओम दं दुर्गायै नमः। ओम दं दुर्गायै नमः। ओम दं दुर्गायै नमः। ओम ललितसुन्दर्यै नमः। ओम कात्यायनाय नमः। लक्ष्मीशवल्वाय नमः। लक्ष्मीश प्रेमस्य वल्लभेश शर्वस्य महासोदर्यै नमो नमः। ओम